शीतलं शीतलं लोके चन्दनादपि चन्द्रमाः। चंद्र चंदनयोर्मध्ये शीतला साधु संगतिः। शीतलतां साधु संगतिं साधयन्तः सुधियः समीक्षकगणाः सनमनं स्वागतं समाचरामि पुनरेकदा उपस्थिता इयमहमस्मि लता अद्यतन कार्यक्रमस्य प्रवाचिका। सत्संगतिं समाचार्य चेतः प्रसादयन्तः अयि प्रिय वीक्षकाः बद्धाञ्जलिम् अभिवन्दनं मत्पक्षतः अपि स्वीकुर्वन्तु। अहं च अस्मि एतस्य अंकस्य प्रवाचकः गवीश द्विवेदी। सुन्दरं हि भाषितं सुभाषितं खलु भवति। अथ संस्कृत साहित्य भाण्डारः तु विविधैः नीतिपरकैः सुभाषितवचनैः संकल्पितः एव अस्ति। दर्शकाः एतादृशैः नीतिसमन्वितैः सुभाषितैः एव वार्तावल्याः समारम्भं वयमपि कुर्मः। आयान्तु एकं बोधगम्यं सुभाषितं भवतां सम्मुखम् अत्र अस्ति प्रस्तूयमानम्। सरितां तु पतिः स्वल्पां मर्यादां सत्यमन्वितः सत्यानुरोधात् समये स्वां नाति वर्तते। सागर मर्यादा का ही अनुसरण करने के कारण अपनी सीमा का थोड़ा भी उल्लंघन नहीं किया करता। मर्यादा के संबंध में समुद्र का यह आचरण निसंदेह अनुकरणीय है। The ocean refrains from transgressing its limits due to adhering strictly to boundaries. Indeed, the ocean's behavior regarding boundaries thereby is unquestionably commendable. सम्यक् सुभाषितम्। वस्तुतः सुभाषिते प्रोक्तं सर्वमपि ज्ञानं न हि केवलं श्रवणमात्रेण प्रत्युत व्यवहारकालेन अस्माकं कृते सफलं भवति। आम्, यस्य साक्षात् प्रयोगः अस्माकं वार्तावल्याः अग्रिमेण प्रवाहि वार्ता प्रभागद्वारा अनुभवितुं शक्यते तावत् अत्र प्रस्तूयन्ते प्रवाहि वार्ताः। लोकसभा निर्वाचनानि आलक्ष्य राजनीतिकप्रचारः तीव्रतया जायमानः अस्ति। आसप्ताहं सर्वेषां राजनीतिकदलानां प्रमुखनेतारः देशस्य विभिन्नराज्येषु प्रचारकार्ये संलग्नाः दृष्टिङ्गताः। भाजपादलस्य वरिष्ठः नेता प्रधानमन्त्री नरेन्द्र मोदी, गृहमन्त्री अमित शाह, भाजपादलाध्यक्षः जेपी नड्डा इत्येतान् समेत्य कांग्रेस नेत्री सोनिया गान्धी, कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे अथ च अन्यदलानां नेतारः प्रचाराभियाने संलग्नाः सन्ति। लोकसभा निर्वाचनानि आलक्ष्य कांग्रेस दलेन स्वीय घोषणापत्रं प्रख्यापितमस्ति। तत्रैव कांग्रेस दलस्य राष्ट्रीयः प्रवक्ता गौरव वल्लभः, अन्यः नेता संजय निरुपमः च त्यागपत्रं दत्तवन्तौ। मद्यनीतिगत धनशोधन भ्रष्टाचार प्रकरणे दिल्ली स्थितेन राउज एवेन्यू इत्याख्येन न्यायालयेन अरविन्द केजरीवालः एप्रिल मासस्य 15 दिनाङ्कं यावत् न्यायिकनिगडने प्रेषितः। तत्रैव बीआरएस इत्येतस्य दलस्य नेत्री के कविता एप्रिल मासस्य 9 दिनाङ्कं यावत् न्यायिकनिगडने प्रेषिता अस्ति। आरजेडी इत्येतस्य दलस्य अध्यक्षाय लालू प्रसाद यादवाय विधायक सांसदानां न्यायालयेन अवैध शस्त्रकरण प्रकरणमालक्ष्य स्थायि निगडनाय पत्रं ख्यापितमस्ति। पश्चिम बंगालस्य मेदिनीपुरे राष्ट्रियान्वीक्षणाभिकरणस्य दले जातम् आक्रमणं 22,200 संजात भूपतिनगर विस्फोटाक्रमण प्रकरणस्य अन्वीक्षणाय प्राप्तवन्तः आसन् अभिकरणस्य अधिकारिणः। कर्करोगस्य रोगिभ्यः देशे समारब्धः अभवत् गृहगतः अनुवांशिकाधृतः चिकित्सा पद्धतिविशेषः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः IIT बॉम्बे इत्यत्र कृतवती एतस्य शुभारम्भम्। ध्येयमेतद् यत् जीन् थेरपी इत्याख्यः अनुवांशिकाधृतः एषः उपचारः विविधमाध्यमैः भवति। रिजर्व बैंक ऑफ इंडिया इत्यनेन एषमः वित्तवर्षाय फर्स्ट मॉनेटरी पॉलिसी इति पत्रकं प्रकाशितम्। मुम्बै नगरे त्रिदिवसीये उपवेशने अनेकेषु महत्त्वपूर्णबिन्दुषु मन्थनम् अभवत्। कुसीदमितिषु अपि जातं न्यूनीकरणम्।
केन्द्रीय आयुर्वेद विज्ञानानुसंधान परिषदि द्विदिवसीय कार्यशालायाः आयोजनं जातम्। केन्द्रीय आयुर्वेद विज्ञानानुसंधान परिषदः कुपोषणाधृतस्य सिकल सेल एनीमिया इत्यस्य अथ च कुपोषणोन्मूलनस्य कार्यं करोति। परिषद अधुना ICMR, एम्स इत्येताभ्याम् अथ च अनेकैः विश्वविद्यालयैः सह अनुसन्धानारम्भं करिष्यति। ज्ञातव्यमस्ति यत् परिषदः देशे 30 संस्थानानि सन्ति। श्रीरामचन्द्रस्य जन्मभूम्याम् अयोध्यायां भक्ताः अतिमात्रं दर्शनार्थं प्राप्नुवन्तः सन्ति। चैत्र रामनवमी पर्व आगम्यमानमस्ति। एतस्मिन् पर्वणि आयोक्ष्यमाणाय राम जन्मोत्सव इति कार्यक्रमाय श्रद्धालवः अत्यन्तम् उत्साहिताः सन्ति। रामभक्तानाम् अधिकसंख्यायाम् आगमनं संवीक्ष्य प्रशासनं सुरक्षाव्यवस्थाः निभालयदस्ति। मानवाधिकार परिषदा गाजा क्षेत्रे तत्काल संघर्ष विरामस्य अथ च इस्राएल देशे शस्त्र प्रतिबन्धपरः प्रस्तावः स्वीकृतः। एषः प्रस्तावः तदा आगतः यदा इस्राएल देशेन अन्ततः संयुक्तराज्य अमेरिका देशस्य आह्वाने गाजा क्षेत्रे नूतन खाद्यमार्गाः उद्घाटिताः। प्रवाही वार्तानां और आइए सतत आपको प्रवाह सीधे लिए चलते हैं बिहार के नवादा, जहां प्रधानमंत्री नरेंद्र मोदी जनसभा को संबोधित कर रहे हैं। ये दोनों गेट पे मैं देख रहा हूं, यानी एक प्रकार से पूरा प्रवाह चल रहा है। ये अद्भुत नजारा है। साथियों, बीते 10 वर्षों में देश ने जिन ऊंचाइयों को छुआ है, देश में विकास के जो काम हुए हैं, एनडीए को मिल रहे विशाल जन समर्थन में उसकी झलक दिख रही है। इसलिए आज पूरा देश कह रहा है, फिर एक बार, फिर एक बार, फिर एक बार, आज पूरा बिहार कह रहा है, फिर एक बार। साथियों, आपको याद होगा, लाल किले से मैंने कहा था, यही समय है, सही समय है। भारत के इतिहास में कई शताब्दियों के इंतजार के बाद ये समय आया है। ये वो समय है जब हम मिलकर काम करें तो भारत विकसित हो सकता है। भारत अपनी गरीबी दूर कर सकता है। हमें इस मौके को गंवाना नहीं है और इसलिए 24 का ये चुनाव बहुत अहम हो गया है। बीते 10 वर्षों में बिहार के लोगों ने देश हित में लिए गए अनेक बड़े निर्णय देखे हैं। आज भारत में, बिहार में आधुनिक इंफ्रास्ट्रक्चर बन रहा है। आज बिहार में आधुनिक एक्सप्रेस वे बन रहे हैं। रेलवे स्टेशनों का आधुनिकीकरण हो रहा है। वंदे भारत जैसी ट्रेनें बढ़ रही हैं। डिजिटल क्रांति ने सरकार की सेवाओं को आपके मोबाइल में पहुंचा दिया है। आज पूरी दुनिया में भारत का डंका बज रहा है। आप मेरी बात से सहमत हैं? भारत का डंका बज रहा है, यूरोप में डंका बज रहा है,
ऑस्ट्रेलिया में डंका बज रहा है, न्यूजीलैंड में डंका बज रहा है, अफ्रीका में डंका बज रहा है, अमेरिका में डंका बज रहा है। कैसे? ये कैसे हो रहा है? कैसे हो रहा है? कैसे हो रहा है? आपने गलत जवाब दे दिया। ये मोदी के कारण नहीं हो रहा है, ये आपके एक वोट के कारण हो रहा है। आपके उस वोट की ताकत है जिसने देश को मजबूत सरकार दी और उसके कारण देश मजबूत कदम उठा रहा है। मुझे विश्वास है बिहार की ये महान धरती विकसित भारत के संकल्प को पूरा करने के लिए अपना भरपूर आशीर्वाद देगी। साथियों, मोदी देश से गरीबी खत्म करने के मिशन में जुटा है। मैं भी आप ही की तरह गरीबी को जीकर यहां आया हूं। मैं कभी भूल नहीं सकता कि 2014 के पहले देश में क्या स्थिति थी। करोड़ों देशवासी कच्चे घरों में रहने को मजबूर थे या बेघर थे। देश के गांवों में ज्यादातर लोग खुले में शौच जाने के लिए मजबूर थे। गरीबों के पास न गैस कनेक्शन था, न नल से जल आता था। गरीब का राशन बिचौलिए खा जाते थे। अस्पताल में इलाज के लिए गरीब को दर दर भटकना पड़ता था। साथियों, गरीब का बेटा मोदी गरीब का सेवक है। मैं जब तक देश के हर भाई बहन की गरीबी दूर नहीं कर लूंगा, चैन से नहीं बैठूंगा। बीते 10 वर्षों में गरीब कल्याण के लिए जो काम हुआ वो आजादी के बाद के 6 दशकों में भी नहीं हुआ था। इसी का नतीजा है कि 10 वर्षों में 25 करोड़ लोग गरीबी से बाहर आए हैं। तो प्रधानमंत्री नरेंद्र मोदी बिहार में चुनावी रैली से संबोधन कर रहे थे। उन्होंने कहा कि हम सब मिलकर काम करें तो भारत में विकास हो सकता है और ये सब आपके वोट की ताकत की वजह से हुआ है कि देश मजबूत हुआ है। फिलहाल आइए देखते हैं शेष वार्तावली। प्रवाहि वार्तानां सतत प्रवाहः एषः अस्मान् अवधानतापरां कर्मनिष्ठतां प्रति प्रेरयति। आम्, अस्माकं कर्मनिष्ठताम् एव स्मारयन्ति अधिविश्वम् उद्घोषिताः विश्वजल विश्वस्वास्थ्यादयः विशिष्टदिवसाः अपि। एते अवधानयोग्याः विशिष्टदिवसाः तु विश्वेन आधुनिके युगे एव उद्घोषिताः। परम् एते विशेषतः परिपालनीयाः निर्देशविषयाः तु मनीषिभिः प्रागेव भारतीय ग्रन्थेषु सन्ति समुपवर्णिताः। तर्हि आयान्तु दर्शकाः अवलोकयामः स्वास्थ्यं प्रति अवधानतार्थं प्रतिवर्षम् आचर्यमाणं विश्व स्वास्थ्य दिवस परं वृत्त विशेषम् एतम्। धर्मार्थ काम मोक्षाणाम् आरोग्यं मूलमुत्तमम्। स्वास्थ्यं प्रति वस्तुतः मानवमात्रं सदा एव चिन्तितं परिलक्ष्यते। अधुनापि स्वास्थ्यं प्रति किमिव मानवः चिन्तयति इति सर्वं ज्ञातुकामाः वयम् एतस्मिन् वृत्तविशेषे प्रस्तुमः किमिव शास्त्राणि विचारयन्ति स्वास्थ्यविषये।
ज्ञान विज्ञान संवलितस्य भारतीय वाङ्मयमात्रस्य बहवः आयामाः प्रकृत्या सह प्रत्यक्षतः परोक्षतः च सम्बद्धाः सन्तः जीवनस्वरूपं स्वस्थं समृद्धं च विधातुं सकलमनुष्यार्थं हि भवन्ति सिद्धाः अतीव उपयोगिनः। अत्र प्रसङ्गः नाम स्यात् आयुर्वेदस्य आहोस्वित् स्वास्थ्यगतसमृद्धेः प्रतीकभूतस्य देवस्य धन्वन्तरेः वा। वस्तुतः अनेकाः प्राचीनाः ज्ञानपरम्पराः जीवनस्य विभिन्नक्षेत्रेषु स्वीयाः उपयोगिताः सर्वतः साधयन्त्यः अस्मत्सविधे प्राचीनाद्यतनाधुनातनरूपेषु जीवन्त्यः उज्जीवयन्त्यः च निरन्तरम् आलक्ष्यन्ते एव। प्राकृतिकतत्त्वानां संरक्षणेन सह स्वास्थ्यविषये आधुनिकस्य चिरपरिचितस्य विचारजातस्य सामञ्जस्यं तु अद्यतनकालस्य अपि आग्रहमात्रम् इति सुविदितमेव तथ्यम्। विश्व स्वास्थ्य संघटनस्य स्वास्थ्य सम्बन्धने मूलावधारणा अस्ति सुस्वास्थ्यं प्रत्येकजनस्य मौलिक अधिकारः अस्ति इति। वैदिक वाङ्मयानुसारेण अपि सर्वे सन्तु निरामयाः इति भारतस्य विचारः अस्ति। भारतीय ज्ञान परम्परानुसारेण अपि जीवेम शरदः शतम् इति उक्तम् अस्ति। चरक संहितायाम् अपि लिखितम् आसीत् धर्मार्थ काम मोक्षाणां शरीरं साधनं हिते इति। निस्सन्देहं मानवजातिः अनेकशताब्दीतः स्वास्थ्यविषये गम्भीरा अस्ति एव। एतदर्थं च आयुर्वेद योग व्यायाम सदृशानां बहूनां स्वास्थ्यसम्बद्धानां प्रकल्पानाम् उपयोगेन अद्यतन समाजः तावन्तमेव लाभम् अवाप्नुवन् अस्ति यावन्तम् एतेषां समेषां प्रकल्पानां प्रारम्भिके काले प्राक्तनकालिकः समाजः नाम स्यात्। समदोषः समाग्निश्च समधातुमलक्रियः प्रसन्नात्मेन्द्रियमनाः स्वस्थ इत्यभिधीयते। स्वस्थतायाः परिभाषाम् अतिरिच्य अपि व्यायामाल् लभते स्वास्थ्यं दीर्घायुष्यं बलं सुखम् आरोग्यं परमं भाग्यं स्वास्थ्यं सर्वार्थसाधनम्। ईदृशेषु एव चरक सुश्रुतादि प्रसिद्ध संहिता सिद्धेषु बहुषु वचनेषु सन्ति आरोग्यस्य तथाविधानि सूत्रजातानि येषामनुसरणं विधाय प्रत्येकं जनः स्वकीयारोग्यस्य रक्षणेन मर्यादितरूपे संसारस्थलाभजातस्य भोगेन निर्धारितस्य पुरुषार्थरूपलक्ष्यस्य साधनेन च संयोजयितुम् अर्हः स्वकं जीवनम्। 7 चक्र सबसे प्रमुख है, इसलिए कि ये 7 चक्र जो है सबसे मेजर नाड़ी है। 3 नाड़ियां हैं 72,000 नाड़ियों में 3 सबसे प्रमुख नाड़ियां हैं इड़ा पिंगला सुषुम्ना। ये इड़ा पिंगला सुषुम्ना जो है आपका स्पाइन एरिया में ऐसे डबल हेलिक्स स्ट्रक्चर जैसा इड़ा पिंगला है और सुषुम्ना सीधा है। ये तीनों जब क्रॉस करते हैं एक साथ होते हैं तब एक मुख्य चक्र प्रमुख चक्र होता है। वस्तुतः भारतीय ज्ञान विज्ञान संबल स्वरूपेषु संस्कृतेषु शास्त्रेषु ग्रन्थेषु वा जीवेम शरदः शतम् इत्याभिः सूक्तिभिः शतवर्षपर्यन्तं स्वास्थ्यान्वितं समृद्धिसमन्वितं च मानवजीवनं विशेषतः अभीष्टम् इति समीक्षितुं शक्यते। निस्सन्देहं साधारणैः अनतिसाधारणैः च व्याधिक्रमैः प्रपीडितैः एतस्मिन् जगति अपि स्वास्थ्यगता चिकित्सा सम्बद्धैः आयुर्वेद योगादीनां विविधैः प्रकल्पैः सह भारतीयं वाङ्मयवैभवम् अतुल्योपयोगिता पुरस्सरं सदैव प्रस्तूयात्। शोभनं वृत्तम् अस्माभिः सर्वैः अपि स्वास्थ्यं प्रति अनिवार्यतः जागरूकैः भाव्यम्। वीक्षकाः कार्यक्रमे अग्रे सरन्तः वयं साम्प्रतं स्वस्वकर्मक्षेत्रे विशिष्टं समाचरद्भिः विद्वद्भिः सह संवादं कुर्मः इति जानन्ति एव भवन्तः। साक्षात्कारक्रमं प्रति अग्रे सर्तुं सिद्धाः स्मः वयम्। तर्हि दर्शकाः कः तावत् अस्ति अद्यतने साक्षात्कारक्रमे विशिष्ट संवादाय समाहूतः अतिथि विशेषः
किं किं च अद्य बोधयति एष अतिथिविशेषः अस्मान् इति ज्ञातुम् अधुना अवलोकयन्तु संवादविशेषम् एतम्। संस्कृत प्रचार प्रसारार्थं संलग्नेषु समूहेषु संघटनेषु वा राजते संस्कृत भारती नाम संघटन विशेषः, यत्र बहवः जनाः सरलं मानकं संस्कृतं तु पठन्ति एव, अथ अहर्निशमपि संस्कृत वैशिष्ट्यं पाठयन्तः अनेके आलक्ष्यन्ते एव। अत्र एव संस्कृत चलचित्रादिषु अपि कथं भारतीयाः प्रादेशिकभाषाः संस्कृतत्वं धारयन्ति इत्यपि मध्ये मध्ये जायते एव सप्रसंगं नाम चर्चा। तावत् सम्बद्धम् एतमेव विषयम् अवलम्ब्य तत्र चेन्नईनगरे विशेषे हि अवसरे जातः साधितसम्पर्कः तमिल संस्कृतभाषयोः विशेषज्ञः डॉक्टर आर रामचन्द्रवर्यः। महोदय, वार्तावल्यां भवतः स्वागतमस्ति। महान् सन्तोषः। जी, मम प्रथमः प्रश्नः एषः यत् कथं भवान् अन्यान् बोधयति यत् तमिळ् संस्कृतिः काचित् पृथक् संस्कृतिः नास्ति अथवा संस्कृतिः ततः पृथक् नाम काचित् नास्ति, वस्तुतः उभयतः संयोजनमस्ति, संस्कृतिः एव वस्तुतः भारतीयसंस्कृतिः वस्तुतः कथं निरूपयति? विशिष्य तमिळ्नाडु मध्ये एकः प्रचारः अस्ति, संस्कृतम् इति वदामः तमिळ् विरोधभाषा इत्येव अस्ति, किन्तु तस्य निवारणार्थमेव वयं विद्वत्परिषत् इति अस्माकमेव विभागः अस्ति, एकः गणः, तद्वारा विचारसत्राणाम् आयोजनं कुर्मः। प्रथमं वयम् एवं कृतवन्तः, तमिळ् भाषा विकासार्थं संस्कृतपण्डितानां योगदानम् आसीत्, एवं संस्कृतस्य विकासार्थं तमिळ् पण्डितानां योगदानम् आसीत्। तमिळ्नाडु मध्ये तमिळ् पण्डिताः संस्कृतविषये तस्य प्रामुख्यम् उक्तवन्तः, विकासार्थं बहु प्रयत्नं कृतवन्तः, एवमेव संस्कृतपण्डिताः तमिळ् भाषायाः विकासार्थं कार्यं कृतवन्तः सन्ति। अतः एतदेव शीर्षकं, तमिळ् भाषा विकासार्थं संस्कृतपण्डितानां योगदानं, संस्कृतभाषा विकासार्थं तमिळ् पण्डितानां योगदानम् इति शीर्षकं स्वीकृत्य विद्वज्जनान् आहूतवन्तः, ते भाषणं कृतवन्तः। कथम् अस्माकं तमिळ्नाडु राज्ये तमिळ् भाषा विकासार्थमपि संस्कृतभाषा विकासार्थमपि कार्यं कृतवन्तः। अनन्तरं तमिळ् ग्रन्थं स्वीकृत्य तमिळ् ग्रन्थे विद्यमान इदानीं सिलप्पदिहारम् इति बहु प्रसिद्धग्रन्थः अस्ति, तमिळ् ग्रन्थः, तत्र विद्यमान सांस्कृतिक अंशाः, संस्कृतसम्बन्ध अंशाः के, तादृशम् एकं विचारसत्रं वयं कृतवन्तः। बहवः तमिळ् स्कालर्स् पण्डिताः आगतवन्तः, ये रिसर्चस् कुर्वन्ति, संशोधनकार्याणि कुर्वन्ति, ते आगत्य कृतवन्तः। एवमेव संस्कृते ये शोधच्छात्राः सन्ति, ते आगत्य सिलप्पदिहारे विद्यमान संस्कृतसम्बन्धविचाराः के, एवमेव। अनन्तरं सामान्यं व्यवहारे पश्यामः, सम्भाषणे वयं वदामः, तमिळ् भाषायां विद्यमानपदानि सन्ति, तमिळ् भाषा इति चिन्तयामः, किन्तु संस्कृतपदानि सन्ति। गीता वा सीता वा इति तमिळ् भाषायां वदामः, किन्तु वस्तुतः सा संस्कृतभाषा। सत्यं सत्यं, तत्र बहूनि पदानि सन्ति, यत्र नाम तमिळत्वं नास्ति, संस्कृतत्वम् अस्ति। एवं बहूनि पदानि व्यवहारे यानि पदानि सन्ति, आयुर्वेदः अस्ति, अनन्तरं तत्र विद्यमान इदानीं कषायम् इति वदामः, तमिळ् भाषायां कषायम् इत्येव प्रयोगं कुर्वन्ति, चूर्णम् इति प्रयोगं कुर्वन्ति। अस्माकं व्यवहारे एव बहूनि पदानि संस्कृतम् इति अज्ञात्वा वयं तमिळ् पदानि इति ज्ञात्वा वयं वदामः, तमिळ् पदानि अपि सन्ति, तानि एव पदानि संस्कृतपदानि अपि सन्ति। सत्यं।
महोदय एवमपि अस्ति यत् वस्तुतः तमिळभाषातः अपि संस्कृते शब्दाः गृहीताः सन्ति, यथा चिबुकादयः शब्दाः एवं तथा चिकुर इत्यादिकं यत्किमपि शब्दभूतम् अस्ति तत्सर्वं तत्र नाम तेषां शब्दानां प्रयोगः जायते। तर्हि नाम एतत्तु कथ्यं यत् केवलं संस्कृते वस्तुतः संस्कृतादेव गृहीताः शब्दाः एवं नास्ति, तमिळभाषातः अपि शब्दाः गृहीताः एव सन्ति। तर्हि अन्यानि उदाहरणानि बहवः शब्दाः तमिळ्भाषातः स्वीकृताः। मीनः इति वदामः, मीनशब्दः तु तमिळ् शब्दः। एवमेव सायङ्कालः इति वयं वदामः। वस्तुतया सायुङ्कालः, कालः इति संस्कृते वदामः, कालम् इति तमिळ्भाषायां वदामः। यथा नमस्कारम् अपि वदन्ति, नमस्कारः इत्यपेक्षया। सायुं नाम सूर्यस्य अस्तमनकालः। अस्तु, पूर्वम् एवम् अस्ति, एवं सः गच्छति, अस्तु, अस्तं गच्छति, अस्तु, नतः भवति, नतः भवति। तदेव सायुं कालः एव सायङ्कालः जातः एवम् इति। अस्तु, शब्दसाम्यं वा अथवा भाषादृष्ट्या अपि? सः एव शब्दः। अस्तु अस्तु, वस्तुतः मूलशब्दः सायङ्कालः एव संस्कृतस्य न तमिळ् अस्तु। तदेव क्रमेण संस्कृते सायङ्कालः इति आगतः। अत्र तु नाम व्याकरणमपि अत्र तत्र अन्तर्भूतमस्ति, कथञ्चित् शब्दसाधनं जायते, परन्तु यथा चिकुर् इत्यादीनां शब्दानां तु शब्दसाधनमपि न जायते पाणिनीय व्याकरणादिदृष्ट्या। तर्हि तत् तुल्गाप्यमिति व्याकरणग्रन्थः अस्ति, तमिळ् व्याकरणग्रन्थः। तत्र यदि तमिळ् मध्ये एकपदं न मिलति, संस्कृते अस्ति चेत् संस्कृतपदं स्वीकुर्वन्तु इति अस्ति। आम्, तत्र किं कुर्वन्ति इति चेत् विषम् इति अस्ति तमिळ् संस्कृते वदामः। यदा तद् पदं तमिळ् मध्ये स्वीकुर्वन्ति चेत् किञ्चित् षकारः नास्ति इति कारणेन षकारस्थाने टकारं वचन्ति, विडम्। अस्तु, विडमुण्डकण्डन् इति शिवस्य नाम। कारणं किं? सः विषं पीतवान्, तस्य कण्ठे विषः अस्ति, विषमस्ति, अतः विषं तस्य कण्ठे अस्ति इति कारणेन विडमुण्डकण्डन्, कण्ठः, तस्य कण्डनं, तस्य कण्ठः, कण्डन् इति वदन्ति। अनन्तरं विषम् इति स्थाने षकारस्थाने, षकारस्य प्रयोगः नास्ति तमिळ् मध्ये, तेन कारणेन षकारस्थाने टकारम्। एवमेव कष्टम् इति वदामः संस्कृते, कट्टम्। अस्तु, डबल् टकारः भवति, षकारस्थाने टकारः। अतः यदि संस्कृतपदं वयं स्वीकुर्मः तर्हि तमिळ् व्याकरणदृष्ट्या यथा प्रयोगः अस्ति तत् कुर्वन्तु इति तुल्गाप्यर् उक्तवान् अस्ति। बहु सम्यक्, एतत् नवीनं तथ्यं तुल्गाप्यं। विचारदृष्ट्या समानविचाराः सन्ति, विचारधारा समाना। तमिळ् व्याकरण साहित्यं स्वीकुर्मः, संस्कृतसाहित्यं स्वीकुर्मः, समानविचारः। वाल्मीकिः रामायणं लिखितवान्, अत्र कम्मन् रामायणं लिखितवान्। व्यासः महाभारतं लिखितवान्, विल्लिपुत्तूरार् अत्र महाभारतं लिखितवान्। अत्र नलचरित्रमस्ति, नैषधचरित्रम् इति वदामः, नलवेण्बा इति अत्र लिखितमस्ति। तत्र कथा समानकथा, अस्तु, भाषा भिन्ना। तावदेव तिरुकुरळ् मध्ये ये विचाराः अस्माकं धर्मशास्त्रेषु सन्ति, ते विचाराः तत्र सन्ति। दानविषये, अस्तु, धर्मशास्त्रविषये, त्यागविषये, बहु विषयः। अतः भारतीयार् उक्तवान् चिन्तनै उण्डुडयाळ् इति। यद्यपि भाषाः भिन्नाः सन्ति, विभिन्नाः भाषाः सन्ति, किन्तु विचारः समानः। अस्तु, बहु सम्यक् महोदय, महान् सन्तोषः। भवता नाम विशिष्य बहूनि तथ्यानि अत्र उद्घाटितानि। वस्तुतः मन्ये संस्कृतज्ञाः अपि तथा न तत्र समीक्षन्ते, तमिळ्भाषिणः अपि तथा न वीक्षन्ते। वस्तुतः एतत् दौर्भाग्यं, परन्तु भवादृशाः जनाः सन्ति यत्र नाम सामरस्यं प्रसारयन्तः सन्ति। तदर्थमहम् अत्र भवते वार्तावल्यै अपि वस्तुतः भवता समयः कल्पितः, तदर्थमपि बहुशः धन्यवादान् वितनोमि। धन्यवादाः। महान् सन्तोषः, एकः अवकाशः
प्रदत्तः एतादृशविचारान् दर्शकाणां कृते सूचयितुम् अवकाशः कल्पितः तदर्थं मदीयधन्यवादान् निवेदयामि। संवादः एषः अतीव प्रेरणाप्रदः आसीत्। समुचितमेव। ज्ञान विज्ञानमयं जगत् जानन्तः वयं साम्प्रतं मनोरञ्जन जगत् प्रति सरामः। निसंशयं दर्शकाः आयान्तु संस्कृतस्वरैः बद्धं सुमधुरं कर्णप्रियं च सङ्गीतम् अत्र सङ्गीत निर्झरी प्रभागे शृण्वन्तु भवन्तः। श्रितकमलाकुचमण्डलधृतकुण्डल कलितललितवनमाला कृष्ण जय जय देव हरे हरे कृष्ण जय जय देव हरे दिनमणिमण्डल मण्डल भवकण्डन मुनिजनमानस हंसा कृष्ण जय जय देव हरे हरे कृष्ण जय जय देव हरे कालिय विषधर भञ्जन जनरञ्जन यदुकुल नलिनदिनेशा कृष्ण जय जय देव हरे हरे कृष्ण जय जय देव हरे श्री जय देव कवेरिदं कुरुते मुदं मङ्गलमोज्ज्वल गीतम् जय जय देव हरे हरे कृष्ण जय जय देव हरे जय जय देव हरे जय जय देव हरे। दर्शकाः वार्तावल्याः साम्प्रतिकः अर्धहोरात्मकः अङ्कः एषः साम्प्रतं समाप्तिं प्रति याति। अंकस्य समाप्तेः घोषणायाः पूर्वम् एकं निवेदनम् अवश्यं ध्यायन्तु। आम्, सङ्गीतश्रवणेन सममेव कार्यक्रमस्य विषये स्वीय प्रतिक्रियाः अपि अवश्यं लिखन्तु। एतदर्थं च अधोलिखितं सङ्केतं सन्धारयन्तु। तावत् सुस्वास्थ्य स्वस्ति कामना पूर्वकं साम्प्रतं कार्यक्रमस्य अत्रैव समापनं संघोषयामः। अग्रिमे सप्ताहे अभिनवाङ्कमादाय पुनः मेलिष्यामः। नमो नमः। जय मंगलम नित्य शुभ मंगलम जय मंगलम नित्य शुभ मंगलम उत्तालक मुनिगे शुभ मंगलम उत्तालक मुनिगे शुभ मंगलम राजर्षि जनकनिगे नित्य मंगलम सुजातक बोळरिगे कल्याण मंगलम राजर्षि जनकनिगे नित्य मंगलम सुजातक बोळरिगे कल्याण मंगलम अष्टावक्र श्वेतकेतुविगे शुभ मंगलम नित्य शुभ मंगलम अष्टावक्र श्वेतकेतुविगे शुभ मंगलम नित्य शुभ मंगलम सर्वरिगू शुभ मंगलम सर्वरिगू शुभ मंगलम शुभ मंगलम शुभ मंगलम